ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ ಇವತ್ತು ನಾವು ಯುಧಿಷ್ಠಿರಕೃತ ಭಾಸ್ಕರ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಈ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುದ್ರಿಂದ ಸಪ್ತ ಅಂದ್ರೆ ಏಳು ಪಟ್ಟು ಹೆಚ್ಚು ಫಲ ಸಿಗ್ತದೆ ರೋಗ ನಾಶವಾಗ್ತದೆ ಪಾಪಗಳು ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ನಾಶವಾಗ್ತವೆ ಕಣ್ಣು ದೃಷ್ಟಿ ಸಮಸ್ಯೆ ದೂರವಾಗ್ತದೆ ಸುಖ ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ನಾವು ಮಾಡುವ ಕೆಲಸದಲ್ಲಿ ಜಯ ನಮ್ಮದಾಗ್ತದೆ ಸೂರ್ಯದೇವರು ಈ ಜಗತ್ತನ್ನು ಬೆಳಗಿಸ್ತಾರೆ ಅದೇ ರೀತಿ ಈ ಮಂತ್ರ ನಮ್ಮ ಆತ್ಮವನ್ನು ಬೆಳಗಿಸ್ತದೆ ಸಾಧ್ಯವಾದರೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿಭಾನುವಾರ ಬೆಳಿಗ್ಗೆ ಕೇಳಿ ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ಭಾಸ್ಕರ ದೇವರು ಇವರಲ್ಲಿ ಯಾರ ಗುರುಗಳು ಎ ವಾಯುದೇವರ ಗುರುಗಳು ಬಿ ಅಗ್ನಿದೇವರ ಗುರುಗಳು ಸಿ ದುರ್ವಾಸ ಮಹರ್ಷಿಗಳ ಗುರುಗಳು ಡಿ ಹನುಮಂತ ದೇವರ ಗುರುಗಳು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಯುಧಿಷ್ಠಿರಕೃತ ಭಾಸ್ಕರ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಭಾಸ್ಕರಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನೆಲ್ಗೆ ಚಾನೆಲ್ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಸ ಬ್ರಹ್ಮಕೇಶು ಲೋಕೇಶು ಸಪ್ತಸ್ವಪ್ಲೇಶು ಚ न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्येषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स <Santhe> ब्रह्मकेषु लोकेषु <kate> सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु स्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते स ब्रह्मकेषु लोकेषु सप्त च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते धन्यवादलु